ओम मनित्रयं नमस्कृत्य दुःखैः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र अस्माकं क्रमे हलन्तनपुंसकलिङ्गप्रकरणस्य दशमं पाठं गतपाठं पठितवन्तः। अस्मिन् दशमे पाठे तत्र विगतपाठे यानि अस्माभिः 12,100 रूपाणि साधितानि, ततः एव 27,500 रूपाणि लब्धुं शक्यन्ते। तत्र अनुनासिकविकल्पनात् द्विर्वचन अनुनासिकयोः विकल्पनात् इति एतद्विषये विगतपाठे उह्यमेषां द्विर्वचनानुनासिकविकल्पनात् रूपाणि अश्वाक्षिभूतानि भवन्तीति मनीषिभिः इति तत्र यः श्लोकः आरब्धः तस्य श्लोकस्य व्याख्यातुः अनुसारं तत्र व्याख्या या कृता वर्तते सा व्याख्या पठितुम् अस्माभिः आरब्धा। तत्र आदौ तु तावत् अश्वाक्षिभूतानि इत्येतस्मात् कथं 27,500 इति अर्थः लभ्यते तस्मिन् विषये पठितं। तत्र अङ्कानां वामतः गतिः भवति इति कृत्वा 27,500 इत्येवं रीत्या संख्या अत्र लब्धा भवति इत्यपि अस्माभिः तत्र श्रुतं। ततः तत्र प्रथमाविभक्तेः एकवचने तत्र 18 रूपाणि भवन्ति, द्विवचने 7 भवन्ति, बहुवचने च 12 भवन्ति, आहत्य 37 रूपाणि प्रथमायां विभक्तौ भवन्ति इति विस्तरेण अस्माभिः तत्र पठितम्। द्वितीयायां विभक्तौ अपि समानानि एव इमानि 27 रूपाणि भवन्ति, आहत्य 74 रूपाणि जायन्ते। तृतीयायां तु विभक्तौ अस्माभिः 86 रूपाणि दृष्टानि, आहत्य 6,000 रूपाणि अस्माकं सविधे लब्धान्यासन्। चतुर्थ्याः विभक्तेः एकवचने 7 रूपाणि पठितानि। ततश्च तत्र द्विवचने औ विभक्तौ परतः यथा प्रथमाविभक्तेः द्विवचने तत्र 48 रूपाणि लब्धानि, तद्वत् नैव एषा तु चतुर्थी खलु। आमामां, यथा भ्यामि परतः एवं तृतीयाविभक्तेः द्विवचने भ्यामि परतः 48 रूपाणि लब्धानि, तद्वदेव तत्र चतुर्थ्याः विभक्तेः द्विवचने अपि 48 रूपाणि अस्माभिः प्राप्तानि। यतो भ्यामि परतः समानः एव विषयः। बहुवचनस्य रूपाणां विषये तु चर्चा कर्तव्या वर्तते। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थम् अस्माभिः पठिताः। तत्र उक्तं भिसितु षण्णां मध्ये गतौ गकारस्य पूजायां ङकारस्य च द्वित्वे षट् तदभावे षट् स्थितान्येव सङ्कलनया 12 एषु विसर्गस्य द्वित्वे 12 अयोगवाहानाम् अट्सु षर्षु चोपसङ्ख्यातत्वेन विसर्गस्य यर्त्वात्।
तस्य तु द्वित्वाभावे 12 स्थितान्येव सङ्कलनया भिसि 24। तथा च तृतीया विभक्तौ 86। तदनन्तरं पठितं चतुर्थ्येकवचने चतुर्णां मध्ये पूजार्थानां त्रयाणां ञकारद्वित्वे तदभावे च षट् गतौ त्वेकमेव सङ्कलनया ङञ् 7 एकारस्य अनण्त्वा नानुनासिकः भ्यामी तु प्राग्वदेव 48 इति। नाम ङे प्रत्यये परतः आहत्य 7 रूपाणि दृष्टानि। द्विवचने तु तृतीयाद्विवचनवत् नाम भ्यामि परतः यथा रूपाणि लब्धानि तद्वत् चतुर्थी द्विवचने अपि 48 रूपाणि अस्माभिः प्राप्तानि। ततः इदानीं चतुर्थी विभक्तेः बहुवचनस्य क्रमः वर्तते। ततः आरभ्य अस्माभिः अग्रे विमर्शः कर्तव्यः वर्तते, गणना कर्तव्या वर्तते। एतावान् विषयः अस्माभिः गते पाठे पठितः। अयञ्च अस्माकं क्रमे तत्र हलन्तनपुंसकलिङ्गप्रकरणस्य 10मः पाठः सम्पन्नः। अधुना तावत् हलन्तनपुंसकलिङ्गप्रकरणस्य अस्य 11 पाठः अस्माकं क्रमे तत्र भवति आरब्धः। 11 अस्मिन् पाठे व्याख्यातारम् अनुसरन्तः अग्रे गच्छामः। यां गणनां वयं ह्यः टिप्पणीपुस्तिकायां लिखन्तः अग्रे गच्छन्तः स्मः अथवा मनसि लिखन्तः अग्रे गच्छन्तः स्मः, तां गणनाम् अनुसृत्य अग्रे अत्र इतोपि विचाराः अधुना क्रियन्ते। तत्र उक्तं भ्यसि तु षण्णां मध्ये, नाम भ्यसि परतः भादौ षड्भादौ षट्के इति खलु उक्तं पूर्वं। नाम भ्यसि परतः अपि 6 रूपाणि भवन्ति। कानि? तत्र पूजार्थकपक्षे गवाङ्भ्यः, गो अङ्भ्यः, गोङ्भ्यः इति। गत्यर्थपक्षे न लोपे सति तत्र गवाग्भ्यः, गोग्भ्यः, गोग्भ्यः एवं रीत्या षड् रूपाणि खलु साधितानि। तत्र कथयन् अस्ति षण्णां मध्ये गतिपूजनयोः प्रत्येकं त्रयाणां, नाम तत्र गडयोर्द्वित्वे षण्णां मध्ये गतिपूजनयोः प्रत्येकं त्रयाणां गडयोर्द्वित्वे एवमेवं प्रत्येकं त्रयाणां नाम कोऽर्थः? गत्यर्थपक्षे न लोपे सति यानि 3 रूपाणि तानि, अपि च तत्र गत्यर्थाभावपक्षे नाम पूजार्थः गत्यर्थाभावपक्षः खलु, तस्मिन् पक्षे च यानि 3 रूपाणि वर्तन्ते तेषां त्रयाणां रूपाणां विषये कथयन् अस्ति। पुनः पठामः। भ्यसि तु षण्णां मध्ये गतिपूजनयोः प्रत्येकं त्रयाणां गडयोर्द्वित्वे 6 एवं खलु। तत्र नलोपपक्षे कथं रूपाणि दृष्टानि? गवाग्भ्यः, गो अग्भ्यः, गोग्भ्यः एवं खलु इति खलु। ततः कथयति गडयो ड नास्ति, यत् किञ्चित् लेखने दोषः जातः वर्तते। अयं प्रायः ङकारः एव, यतोहि तत्र
नाञ्चेः पूजायाम् इत्यनेन नलोपाभावपक्षे यानि रूपाणि लभ्यन्ते तानि तु गवाङ्भ्यः गोअङ्भ्यः गोङ्भ्यः इत्येवं रीत्या सन्ति। तत्र तु डकारः नास्ति, डकारः तु क्वापि नास्ति, एवं खलु। अतः गत्यर्थकपक्षे गकारस्य गवाग्भ्याम् इत्यादिषु त्रिषु, अपि च पूजार्थपक्षे ङकारस्य, एवं खलु, गवाङ्भ्यः इत्यादिषु द्वित्वे षट्, नाम उभयत्रापि त्रीणि रूपाणि वृद्धानि खलु, नाम अधिकानि जातानि खलु। अतः षड्रूपाणि वृद्धानि। सम्यक् कथयति। तदभावे तु षट् स्थितान्येव, नाम तदभावे तु षड्रूपाणि स्थितान्येव। सम्यक् कथयति। सङ्कलनाया 12, एवं खलु। तर्हि एतावता 12 आगतानि सन्ति, नाम तद् गडयोः द्वित्वे अद्वित्वे च, गडयोः द्वित्वपक्षे षट्, तदभावपक्षे षट्, अपि च गकारस्य क्षन्तव्यः ङङयोः द्वित्वपक्षे षट्, तदभावे षट्। तर्हि प्रकृते 12 रूपाणि लब्धानि, परन्तु द्वित्वं केन, गकारस्य द्वित्वं केन इति चेत् अनचि च, ङकारस्यापि द्वित्वं केन इति चेत् अनचि च, एवं खलु। कथयति। एषु यकारस्य, नाम सर्वत्र यकारः अस्ति खलु, गवाग्भ्यः इति वा भ्यसः यकारः अस्ति। प्रकृतेपि नाम तत्र नलोपाभावपक्षेपि यकारस्तु अस्ति एव, गवाङ्भ्यः इति तत्र कथयन् अस्ति। एषु यकारस्य ञणोमयः इति द्वित्वे 12, नाम यथा भ्यामि परतः अस्माभिः द्वित्वं कृतं खलु, तद्वत् प्रकृतेपि ञणोमयो इत्यनेन 12 रूपाणि भवन्ति। सम्यक् कथयति। तदभावे तु 12 स्थितान्येव। सम्यक्। तर्हि सङ्कलनया 24, नाम एतावता 24 रूपाणि जातानि वर्तन्ते भ्यसि परतः, एतावन्ति एव न, इतोपि वर्तन्ते। कथयति। एषु विसर्गस्य द्वित्वे 24, अनचि च इत्यनेन विसर्गस्य द्वित्वं भवति 24, तदभावे 24 स्थितान्येव। सङ्कलनया भ्यसि 48, नाम प्रकृते भ्यसि परतः अपि तत्र 48 रूपाणि एव भवन्ति, एवं खलु। तथा च चतुर्थ्यां विभक्तौ, नाम आहत्य यदि अत्र वयं परिगणनं कुर्मः तर्हि चतुर्थ्यां विभक्तौ एकवचने कति रूपाणि, 7 साधितानि खलु, द्विवचने कति, 48 इति एव एतावन्ति साधितानि खलु। पुनः बहुवचने पुनरपि अस्माभिः 48 इत्येवं रीत्या रूपाणि साधितानि खलु। तर्हि 3+100 तदेव कथयति। तथा च चतुर्थ्यां विभक्तौ आहत्य 3+100, नाम 103 एतावन्ति रूपाणि भवन्ति। सम्यक्। तर्हि एतावता तृतीयां विभक्तिं यावत् कति रूपाणि सिद्धानि आसन्, 60 रूपाणि। तत्र 3+100 इतोपि योजयामः यदि, तर्हि तत्र 63 रूपाणि एतावता जातानि वर्तन्ते। लक्ष्यमस्ति 27,500। अस्तु, इदानीम् अग्रे गच्छामः। ङसौ, यदि भवन्तः एतां गणनां विलिख्य स्थापयन्ति स्पष्टता भवति। अस्तु, ङसौ इदानीं पञ्चमी विभक्तेः आरम्भः भवति। तत्रापि पञ्चमी विभक्तेः एकवचनं ङस् इति प्रत्ययः परतः वर्तते। कथयति। ङसौ तु पूजायां त्रयाणां रूपाणां ञकारद्वित्वे तदभावे षट्। आम्, अत्र इतः अपि पूर्वं तत्र किम् अवधेयं तन्नाम, अस्माभिः ङसि प्रत्यये परतः आहत्य कति रूपाणि साधितानि इति चेत्, नलोपाभावपक्षे 3। कानि? गवाञ्चः, गो अञ्चः, गोञ्चः,
नलोपाभावपक्षे एकमेव किं गोचः इति तत्र कथयति न ङसौ तु पूजायां त्रयाणां रूपाणां ञकारद्वित्वे ञकारस्य द्वित्वं भवति केन अनचि च इत्यनेन एवं खलु तदभावे च षट् त्रीणि ञकार एकञकारपक्षे द्विञकारपक्षे च त्रीणि आहत्य षड् भवन्ति गतौ त्वेकं स्थितमेव सङ्कलनया सप्त सम्यक् सङ्कलनया सप्तरूपाणि भवन्ति एतावता अग्रे कथयति येषु विसर्गद्वित्वे सप्त तदभावे तु सप्त स्थितान्येव सङ्कलनया ङसौ चतुर्दश तर्हि ङसि नाम पञ्चमी विभक्तेः एकवचने तत्र चतुर्दशरूपाणि आहत्य भवन्ति सम्यक् एतदपि विलिख्य एकत्र स्थापयामः अग्रे कथयति भ्यामिभ्यसि च प्राग्वत् प्रत्येकम् अष्टाचत्वारिंशत् एवं खलु परिवर्तनं नास्ति यथा पूर्वं भ्यामे 48 साधितानि भ्यसि च 48 साधितानि तद्वदेव रूपाणि भवन्ति ततः कथयति किं कथयति तन्नाम तथा च पञ्चम्यां विभक्तौ 10+100 इति कथयति खलु कथं पश्यन्तु एकवचने 14 साधितानि खलु तत्र द्विवचनस्य 48 योजयामः 62 जातानि तत्र पुनः 48 योजयामः 10+100 भवति सम्यक् इदानीं तत्र आहत्य कियत् प्रचलति एतावता अस्माभिः चतुस्ॄणां विभक्तीनां 63 रूपाणि साधितानि आसन् खलु तत्र पुनः इदानीं पञ्चम्याः विभक्तेः रूपाणि अपि योजयामः 10+100 इति तानि इमानि आहत्य 73,300 रूपाणि एतावता लब्धानि वर्तन्ते समीचीनम् अस्तु इदानीं षष्ठ्याः विभक्तेः क्रमः तत्र कथयति ङसि तु ङसिवत् चतुर्दश नाम ङस् प्रत्यये परतः तु यथा अस्माभिः पञ्चमी विभक्तेः एकवचने 14 रूपाणि साधितानि तद्वद् प्रकृते अपि 14 रूपाणि एव साध्यन्ते सैव प्रक्रिया समाना अस्ति प्रत्ययोऽपि यतः ङसि ङस् इत्यनयोः अवशिष्टं रूपमपि समानं भवति ङस् अस् इत्येव अतः समानरूपेण अत्र 14 रूपाणि भवन्ति सम्यक् ओसि नाम षष्ठी विभक्तेः द्विवचने ओस् इति प्रत्ययः भवति तत्र कथयति ओसि तु चतुर्णां मध्ये तत्र पूर्वमुक्तं खलु किं 4 शेषे दशके इति खलु नाम ओस् आम् ङि एते सर्वेपि शेषदशके अन्तर्भवन्ति अतः ओसि परतः 4 रूपाणि पूर्वं पठितानि तत्र नलोपाभावपक्षे गवाञ्चोः गो अञ्चोः गोञ्चोः इति 3 रूपाणि तदभावपक्षे नाम गत्यर्थकपक्षे नलोपपक्षे गोचोः इति 4 रूपाणि आहत्य पठितानि तत्र कथयति ओसि तु चतुर्णां मध्ये पूजायां त्रयाणां ञकारस्य द्वित्वे अनचि च इत्यनेन एवं खलु तदभावे च षट् एवं खलु ञकारस्य तत्र त्रयाणां विषये उच्यते गतौ त्वेकमेव सङ्कलनया सप्त सम्यक् एतावता 7 लब्धानि येषु विसर्गस्य द्वित्वे तदभावे च 14 एवं खलु तर्हि अत्रापि नाम नैव एतावता ओसि परतः एवमेव ओसि परतः अपि 14 रूपाणि एव अत्र जातानि सम्यक् ततः कथयति आमि तु चतुर्णां मध्ये आमि परतः अपि 4 रूपाणि आसन् खलु कानि कानि तानि
गवाञ्चां गो अञ्चां गोञ्चाम् एवं खलु। किञ्च अनुनासिकलोपपक्षे गोचाम् इति एकमेव रूपम् आसीत्। सम्यक्। आम्, तर्हि तत्र कथयति आमितु चतुर्णां, नाम चत्वारि यानि रूपाणि, तत्र चतुर्णां मध्ये पूजायां त्रयाणां त्रिषु ञकारस्य द्वित्वे षट् एवं खलु। ञकारस्य द्वित्वपक्षे त्रीणि, तदभावपक्षे त्रीणि, आहत्य षट् भवन्ति एवं खलु। गतौत्वमेकमेव। गत्यर्थकत्वे सति तु एकमेव भवति। सङ्कलनया सप्त, आहत्य सप्त लब्धानि। तत्र कथयति एषु मकारस्य द्वित्वे, नाम सर्वत्रापि अन्ते आमः मकारः अस्ति खलु, तस्य द्वित्वम् अनचि च इत्यनेन। सम्यक्। कथयति द्वित्वे तदभावे च चतुर्दश, नाम अत्र बहुवचने अपि चतुर्दश रूपाणि एव भवन्ति। कथयति तथा च षष्ठ्यां द्विचत्वारिंशत्। कथम्? एकवचने चतुर्दश, द्विवचने अपि चतुर्दश, आहत्य अष्टाविंशतिः। पुनः तत्र चतुर्दश योजयामः यदि, तर्हि आहत्य द्विचत्वारिंशत् रूपाणि अत्र अस्माभिः सम्प्राप्तानि षष्ठ्यां विभक्तौ। तर्हि एतावता पूर्वं 370 रूपाणि जातानि आसन्। अत्र वयं 240 इतोपि योजयामः, तत्र 15,400 एतावता लब्धं वर्तते। सम्यक्। इति षष्ठी विभक्तिः। इदानीं सप्तम्यां विभक्तौ तत्र अग्रे रूपाणि साधनीयानि। तत्र एकवचने आदौ चर्चा क्रियमाणा वर्तते। ङौ, आदौ तु ङौ परतः कति रूपाणि साधितानि इति स्मरामः। 4 रूपाणि साधितानि। कथं? तत्र नलोपाभावपक्षे गवाञ्चि, गो अञ्चि, गोञ्चि इमानि त्रीणि, नलोपाभावपक्षे गोचि इति एकञ्च रूपं साधितं। सम्यक्। तर्हि कथयति ङौ पूजायां, नाम पूजार्थे तत्र यत्र नलोपः न भवति, नाञ्चैः पूजायाम् इति निषेधेन। कथयति ङौ पूजायां त्रयाणां ञकारस्य द्वित्वे, नाम त्रयाणां ञकारस्य तत्र द्वित्वं क्रियते, तदभावे च षट् एवं खलु। गतौ एकं, गतौ तु एकमेव भवति, आहत्य सप्त एतावता लब्धानि खलु। तदेव कथयति सङ्कलनया सप्त। कथयति एषु अन्त्यस्य इकारस्य अनुनासिकत्वे तदभावे च चतुर्दश एवं खलु। अतः सप्तमी विभक्तेः एकवचने अपि 14 रूपाणि एव लब्धानि। सम्यक्। ओसि प्राग्वत् 14, ओसि परतः पूर्ववदेव 14 रूपाणि अत्र लब्धानि। सम्यक्। कथयति सुपि तु 12 मध्ये, सुपि 12 रूपाणि आसन् खलु, सुपि परतः वा न वा। तत्र नलोपाभावपक्षे तदेव कुगागमविकल्पद्वारा च अस्माभिः नाम 10 रूपाणि साधितानि एवं खलु। 9 रूपाणि साधितानि। ततः नाम गत्यर्थकपक्षे नलोपपक्षे च 3 रूपाणि साधितानि। तर्हि नलोपाभावपक्षे तत्रापि धुटः विकल्पेन कानि 9 रूपाणि साधितानि एकवारं स्मरामः किम्? गवाङ्क्षु, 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 नाम गवाङ्क्षु नाम चयोः द्वितीया शरीपौष्करसादृतवाच्यम् इत्येव खलु। तत्र उक्तं खलु पूर्वं कुक्पक्षे तु तस्य असिद्धत्वात् जष्ट्वाभावे पक्षे चयो द्वितीया
द्वितीयादेशात् त्रीणि रूपाणि वर्धन्ते एव इति उक्तं खलु। अतः तत्र 12 रूपाणि आसन् इति अस्माभिः स्मृतम्। अतः एव सूत्रकारमते 900 रूपाणि एव पूर्वं पठितानि, परन्तु वार्तिकमपि यदि अत्र योजयामः तर्हि तु 1200 रूपाणि भवन्ति। अतः सुपि परतः 12 रूपाणां सङ्कलना कृता वर्तते। सम्यक्। तत्र पुनः वदामि, गवाङ्क्षु गवाङ्क्षु गवाङ्क्षु। सम्यक्। एवमेव तत्र प्रकृतिभावपक्षे गो अंक्षु गो अंक्षु गो गोंक्षु। पूर्वरूपपक्षे गोञ्चु गोङ्क्षु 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 गोङ्क्षु। एवं रीत्या 9 रूपाणि। नलोपपक्षे तु गवाक्षु गो अक्षु गोक्षु इति 3 रूपाणि साधितानि। आहत्य 12 रूपाणि अस्माभिः साधितानि। तत्र 12 रूपाणि यानि वर्तन्ते तेषां विषये व्याख्याता कथयन्नस्ति। किं कथयन्नस्ति तद् पश्यामः। कथयति, सुपि तु 12 मध्ये पूजायां कुगभावपक्षे ङकारस्य द्वित्वे 3। नाम यस्मिन् पक्षे कुक् न भवति, सम्यक्, तस्मिन् पक्षे यः ङकारः अस्ति तस्य द्वित्वम् अनचि च इत्यनेन 3। एवं खलु। तदभावे तु 3 स्थितान्येव वा न वा। नाम कुक् यस्मिन् पक्षे न भवति, यत्र केवलः ङकारः वर्तते, एवं खलु, तत्र अयं विषयः उच्यमानः वर्तते। तत्र 3, तदभावे तु 3 स्थितान्येव। सङ्कलनया 6, एतावता 6 लब्धानि। सम्यक्। कथयति, कुक् पक्षे तु चयोः द्वितीयाक्षरी इति द्वितीयादेशे खकारवन्ति 3। सम्यक् स्मारयन् अस्ति। नाम एवं रीत्या खकारवन्ति 3 रूपाणि अपि तत्र लब्धानि। कथयति, तदभावे तु ककारवन्ति 3। तदभावे ककारवन्ति 3 भवन्ति। आहत्य सङ्कलनया 6 रूपाणि भवन्ति। एवं खलु। तर्हि कथयति, षण्णाम् येषां ङकारद्वित्वे 6। नाम कुकपक्षे अपि यः ङकारः श्रूयमाणः वर्तते तस्य ङकारस्य द्वित्वे 6। कथयति, तदभावे तु 6 स्थितान्येव। सङ्कलनया 12। एवं खलु। 6 पूर्वं साधितानि वर्तन्ते, 12 इमानि च साधितानि वर्तन्ते। सम्यक्। कथयति, तर्हि एतावता 18 जातानि। सम्यक्। अग्रे कथयति, येषां 12 नाम तत्रैव कुकः पक्षे ङकारस्य यद्वित्वं कृतम्, एवं किल। येषां 12 शरः खयः संस्कर्ता इत्यत्र वार्तिकं पठितं खलु। इति षकारद्वित्वे 12। एवं खलु। सर्वत्र क्ष क्ष इत्यत्र षकारः श्रूयमाणः वर्तते खलु, तस्य 12। तदभावे तु 12 स्थितान्येव। कति जातानि? 24। 6 पूर्वं सन्ति, तानि अपि स्वीकर्तव्यानि। 24 जातानि। सम्यक्। सङ्कलनया 24। कथयति, शरोचि इति निषेधस्तु न तस्य सौत्र सिद्धत्वमात्रविषयात् इति। तत्र शरोचि इति सूत्रं किं कथयति, कस्याम् अवस्थायां निषेधं करोति। तत्र अचिपरे शरः द्वेन स्तः इति योऽयं निषेधः अस्ति, सः तु अत्र न प्रवर्तते। कुतः? कथयति, तस्य सौत्रसिद्धत्वमात्रविषयत्वात् इति। नाम क्षन्तव्य, सौत्रद्वित्वमात्रविषयत्वात्। नाम सूत्रेण उक्तं यद्वित्वं तस्य एव निषेधः तेन क्रियते। वार्तिकेन उक्तस्य द्वित्वस्य निषेधः शरोचि इत्यनेन न क्रियते। अस्तु। तथा च कुक्पक्षे 24, कुगभावपक्षे 6 स्थितान्येव। सङ्कलनया 30। एवं खलु। एतावता 30 जातानि। यतोहि पूर्वं कुगभावपक्षे 6 रूपाणि साधयित्वा वयम् आगताः स्मः। सम्यक्। 30 कथयति।
एतत्तु पूजार्थे यत्र न लोपः न भवति तस्मिन् पक्षे इमानि रूपाणि उक्तानि। गतौ कथयति। गतौ तु त्रयाणां ककारस्य द्वित्वे त्रीणि, एवं खलु। अनचि च तदभावे तु त्रीणि स्थितान्येव, एवं खलु। आहत्य षड्, एवं खलु कथयति। षण्णाम् येषां खयः शरः इति षकारद्वित्वे षट्, नाम षकारस्य द्वित्वं क्रियते। तदेव वार्तिकं पूर्वं। तदभावे तु षट् स्थितान्येव, सङ्कलनया 12। सम्यक्, षट् पूर्वं साधितानि, 12 अत्र साधितानि। तथा च सङ्कलनया गतौ पूजायां च 240, एवं खलु। आहत्य 240 रूपाणि एतावता जातानि वर्तन्ते सुपि। तत्रापि कथयति येषाम् अन्त्यस्य अनुनासिकत्वे, सर्वत्र अन्ते एतेषां स्वरः दृश्यते। कः? उ उ इति। तत्र गवाक्षु इत्यादीनि वा भवेयुः, गवाङ्क्षु इत्यादीनि वा भवेयुः, तत्र सर्वत्रापि अन्ते उकारः दृश्यते, अणदृश्यते। कथयति अनुनासिकत्वे तदभावे च सुपि 24। तर्हि सुपि परतः आहत्य 24 रूपाणि भवन्ति। एतावन्ति रूपाणि कस्यामपि विभक्तौ न लब्धानि वर्तन्ते। सम्यक्। तर्हि पश्यामः, अत्र यद्यपि व्याख्यातापि गणनां कुर्वन् अस्ति, वयमपि गणनां कुर्मः। तत्र सप्तमी विभक्तेः एकवचने अस्माभिः 14 रूपाणि साधितानि, तत्र द्विवचने अपि 14 रूपाणि साधितानि, आहत्य 28। तत्र पुनः वयं बहुवचनस्य 24 रूपाणि अपि योजयामः यदि, तर्हि तत्र 1200 रूपाणि लभ्यन्ते, एवं खलु। नाम सप्तम्यां विभक्तौ एव 1200 रूपाणि लभ्यन्ते। तर्हि एतावता षष्ठीं यावत् अस्माभिः कति रूपाणि साधितानि आसन् पूर्वं? 15,400। इदानीं सप्तम्याः अपि रूपाणि तत्र योजयामः यदि 27,500 रूपाणि अत्र लभ्यन्ते। सम्यक्। इदानीं व्याख्याय पुनः आहत्य इदानीं सङ्कलनां कुर्वन्नस्ति। भवन्तः यां सङ्कलनां स्वटिप्पणीपुस्तिकायां लिखितवन्तः सन्ति, तया सङ्कलनया एतां सङ्कलनां पुनः मेलयन्ति यदि, यद्व्याख्याता तत्र कथयन्नस्ति, तर्हि इतोपि स्पष्टता भवति। एवञ्च व्याख्यातारं पश्यन्तु। एवञ्च सु अर्थात् सुप्रत्यये परतः 18, एवं खलु। औ 7, जस् 12 आहत्य प्रथमायां 37। सम्यक्। द्वितीयां कथयति अम् 18, औट् 7, जस् अर्थात् जसि परतः नाम विभक्ति निर्देशः, नाम तत्तद्विभक्तौ परतः कति भवन्ति इति अर्थः। 12 नैव शस् 12, एवं खलु। आहत्य द्वितीयायां 37। सम्यक्। टा 14। भवन्तः यदि लिखितवन्तः टिप्पणीपुस्तिकायां तदपि मेलयन्तः भवन्तु। यद्यपि सम्यगेव सर्वं, यतोहि आहत्य गणना अस्माकं सविधे सम्यक् लब्धा वर्तते। भ्याम् 48, भिस् 24, आहत्य तृतीयायां 60। सम्यक्। ङे 7, भ्याम् 48, भ्यस् 48, आहत्य चतुर्थ्यां 3+100। सम्यक्। ङसि अर्थात् पञ्चम्यां 14, पञ्चमी एकवचने 14। ङसि एतदनन्तरं सर्वत्र यत् एकं डेश् मध्ये स्थापयन् अस्ति तत् चिह्नं स्थापयामः। मम लुप्तं वर्तते, भवतां पुस्तके यदि सम्यक् तर्हि चिन्ता नास्ति। ङसि आम्, किं कथयति? 14,
ततः भ्यामिभ्यसोः अष्टाचत्वारिंशत् नाम भ्यामि परतः अपि अष्टाचत्वारिंशत् भ्यसि परतः अपि अष्टाचत्वारिंशत् इति भावः। अतः एव तत्र द्वयम् इति लिखति अग्रे, नाम उभयत्र अष्टाचत्वारिंशत् अष्टाचत्वारिंशत् इति भावः। आहत्य पञ्चम्यां दशाधिकशतं। सम्यक्। अग्रे कथयति ङस् चतुर्दश, ओस् चतुर्दश, आं चतुर्दश, आहत्य षष्ठ्यां द्वाचत्वारिंशत्, ङि चतुर्दश, ओस् चतुर्दश, एवं खलु। सुप् चतुरशीतिः, आहत्य सप्तम्यां द्वादशाधिकं शतं। ततश्च सङ्कलनय नाम एतेषां यदा सर्वेषामपि योगं कुर्मः, पञ्चशतानि च विंशतिश्च सप्त च रूपाणि, अर्थात् 27,500 रूपाणि भवन्ति इति भावः। सम्यक् कथयति। इति गवाक्षब्दप्रक्रिया। तर्हि पश्यन्तु, एतावन्ति अत्यधिकानि रूपाणि अस्माभिः एतावता कस्यापि शब्दस्य न दृष्टानि। संस्कर्ता इत्यत्रापि यद्यपि रूपाणि साधितानि, परन्तु तत्रापि अष्टोत्तरशतं रूपाणि साधितानि। किञ्च आरम्भात् एतावत् पर्यन्तम् अस्माभिः सर्वमपि शास्त्रं सम्यक्तया श्रुतम्। अत्र एतेषां रूपाणां तदेव अनचि च इति द्वित्वस्य, अपि च अणोप्रगृह्यस्य अनुनासिकः इति अनुनासिकस्य विकल्पेन एव, किञ्च मध्ये वार्तिकानि अपि आश्रितानि, अणोमयो द्वे वाच्ये शरः खयः इति। एतेषां विकल्पद्वारा एतावन्ति रूपाणि अस्माभिः तत्र साधितानि। तर्हि महान् कश्चन विशेषः अत्र अस्माभिः अस्यां गवाक्षब्दस्य यात्रायां सम्मुखीकृतः। एवञ्च मित्राणि, वयं जानीमः चकारान्तान् शब्दान् वयं पठन्तः स्मः। चकारान्तेषु शब्देषु इदानीम् एकः तु अवाच् अथवा अवाञ्च् इति शब्दः पठितः। द्वितीयः अपरः शब्दः अत्र पठ्यमानः वर्तते, यः तस्य शब्दस्य विषये इदानीं वयम् अग्रे पठामः। तत्र सोऽयम् अग्रिमः शब्दः परिचाययितुम् इष्यते व्याख्यात्रा। तिर्यञ्च इति शब्दः चकारान्तः भवति, परन्तु कथं तस्य सिद्धिः भवति इति व्याख्याता तत्र कथयति इदानीम् अग्रे। आरम्भं करोति तिर्यक् इति, मूले तिर्यक् इति रूपम् एकं प्रदत्तं वर्तते खलु, तस्य कथं चकारान्तत्वम् इति व्याख्याता इदानीं कथयति। तिरः अञ्चति इति विग्रहे ऋत्विगादिना क्विन्, एवं खलु, ऋत्विगदद्रिक्सृगद्दिगुषणिगञ्चयुजिकृञ्चाञ्च, यतोहि अच् धातुः तत्र पठितः खलु, अतः ऋत्विगदद्रिक्सृगद्दिगुषणिगञ्चु अञ्चु अञ्चु अतः क्विन् भवति। तिरः, तिरस् इति उपपदे सति तिरस् इति अव्ययं भवति। तिरोगत्यर्थपरकः, परकम् अव्ययं भवति। कथयति क्विन् जातः, तर्हि का स्थितिः लब्धः? तत्र तिरस् अञ्च् इति खलु, यतो तिरः इति सकारान्तम् अव्ययं भवति, तिरस् अञ्च्। ततः कथयति गतौ, नाम उपपदसमासः अत्र वर्तते। तिरस् इति उपपदे सति अञ्चधातोः क्विन् भवति, क्विनः सर्वलोपः भवति, तदेव उपपदमतिङ् इत्यादिना समासः भवति। उपपदसमासश्च अग्रे विस्तरेण पठिष्यते इत्युक्तमेव। सम्यक्, अस्तु। तर्हि तिरस् अञ्च्, सम्यक्। कथयति गतौ अनिदिताम् इति न लोपः। का स्थितिः आयाता? तिरस् अच्, तदेव कथयन् अस्ति अग्रे। तिरस् अच् इत्यस्मात् तत्र चकारः हल्त्वेन ग्राह्यः, तत्र अकारः न दृश्यते, अतः
नैव अकारः दृश्यते, सः लोपनीयः। सम्यक्। तर्हि तिरस् अच् यदि भवतां पुस्तके सम्यक् अस्ति तर्हि तु क्लेशो नास्ति। अस्तु, तिरस् अच् इत्यस्मात् सुबुत्पत्तिः, एवं खलु। स्वमोर्लुक् केन नपुंसकाच्च किम् अवशिष्टं? तिरस् अच् कथयति? प्रत्ययलक्षणविरहात् असर्वनामस्थानत्वान् ननुं, नाम लुका लुप्ते सति प्रत्ययलक्षणत्वं न भवति, अतः नुमपि न भवति। कथयति? अभत्वात् अचः इत्यल्लोपो न, नाम अचः इत्यनेन अच् इत्यस्य अकारस्य लोपोऽपि न भवति। कुतः? भत्वं नास्ति अतः। कथयति? तत्र तिरसस्तिर्यादेशः इति, तत्र तिरसस्तिर्यलोपे इति सूत्रं वर्तते, अग्रे पठिष्यते अस्माभिः। एतेन तिरस् इत्यस्य स्थाने तिर् इति आदेशः, तिरि इकारान्तः आदेशः तिरि इति, तत्सूत्रम् अग्रे पठिष्यते इत्युक्तमेव। तिरि अच् इति खलु स्थितिः जाता। तच्च सूत्रम् अस्माभिः नाम तिरसस्तिर्यलोपे इति सूत्रं षष्ठाध्यायस्य तृतीयपादस्य 94तमसूत्रत्वेन द्रष्टुं शक्यम्, एवं खलु। इदं सूत्रं पूर्वं पठितम् इति क्षन्तव्यः इति स्मरन्नस्मि। सत्यं पठितमस्ति खलु, हलन्तपुल्लिङ्गप्रकरणे पूर्वं पठितमस्ति, अग्रे कुतः पठिष्यते, अतः अहमेव भ्रान्तः अस्मि, परन्तु स्मृतं समये। तत्र तिर्यङ् तिर्यञ्चौ तिर्यञ्चः इत्यादीनि रूपाणि खलु साधितानि, तावदेव। अतः अत एव तत्सूत्रम् अत्र पूर्णतया नोक्तवान्, अध्येतारः स्वयं स्मरिष्यन्ति इति भावः। अस्तु, तर्हि तेन तिरि इति आदेशः कृतः खलु। आं, तर्हि का स्थितिः? किं कथयति अग्रे व्याख्याता? इयण्, इको यणचित्तेन इयण् भवति, नाम तिरि अच् इत्यवस्थायां तिरि इत्यत्र इकारस्य स्थाने यकारः आगच्छति, अतः तिर् य अच् तिर्यच्। कथयति? क्विन् प्रत्ययस्य इति कुत्वस्य असिद्धत्वात् चकारस्य चोः कुः इति कुत्वं तिर्यक् जष्टचर्त्वे इति भावः, नाम जष्टं भवति तिर्यग् इति, तदनन्तरं वावसाने इत्यनेन विकल्पेन चर्त्वं भवति। तिर्यक् तिर्यग् इति रूपद्वयं तत्र लभ्यते इति। सम्यक्। अग्रे एकवचने रूपद्वयम् अस्माभिः साधितं, तर्हि एवं रीत्या तिर्यच् इति शब्दः अत्र भवति विशेषः। सम्यक्। अग्रे कथयति? तिर्श्ची, नाम द्विवचने तिर्श्ची इति रूपं भवति। कथयति? तिरस् अच् औ इति स्थिते औङः श्याम्, नाम औ तद् नपुंसकाच्च इत्यनेन सूत्रेण औ स्थाने शी इति आदेशः भवति। पूर्वं समोर्लुकमय केन उक्तः? स्वमोर्नपुंसकात् इत्यनेन, न तु नपुंसकाच्च इति। यदि तथा उक्तं तर्हि परिष्करणीयम्। अस्तु, नपुंसकाच्च इत्यनेन औ स्थाने शी, का स्थितिः जाता? तिरस् अच् इ। कथयति? भत्वात् अचः इत्यल्लोपः, अधुना भत्वम् अस्ति, यतोहि सर्वनामस्थानसंज्ञकः प्रत्ययः परतः नास्ति। सुडनपुंसकस्य अनपुंसकस्य एव सुट् सर्वनामस्थानसंज्ञकः। सम्यक्। तर्हि का स्थितिः जाता? तिरस् च इ। सम्यक्। कथयति? अल्लोपे इत्युक्तेः न तिर्यादेशः इति, एवं खलु। तत्र किमुच्यते? अलुप्ताकारे अञ्चतौ वप्रत्यये परे तिरसः तिर्यादेशः स्यात्, नाम परतः अल्लोपः न जातः स्यात् इति। प्रकृते तु अल्लोपः जातः अस्ति, अतः तिरि इति आदेशः तिरसशब्दस्य स्थाने न भवति इति भावः। सम्यक्। तदेव स्मारितवान्, तिर्यस्तिर्यलोपे इत्यस्य सूत्रार्थं स्मारितवान्। अल्लोपे इत्युक्तेर्न तिर्यादेशः। सम्यक्।
कथयति सस्यश्चुत्वेन श इति भावः तर्हि तिरश् च ई तिरश्ची इति द्विवचने रूपं नाम प्रथमाविभक्तेः द्विवचने इदं रूपं सिद्धं भवति। बहुवचने किं रूपं मूले उक्तं तिर्यञ्चीति। तत्र कथयति तिरस् अच् इत्यस्मात् जसि जश्शसोः शिः नाम जस् स्थाने शी भवति। कथयति सर्वनामस्थानत्वान् नुम् नाम तिरस् अच् इ इत्यवस्थायां नुम् भवति। तिरस् अनच् इ इति खलु लभ्यते। अनुस्वारपरसवर्णं नाम नकारस्य नश्चापदान्तस्य झलित्यनेन अनुस्वारः तस्य परसवर्णत्वं च भवति एवं खलु। तिर्यञ्च इ तिरस् अञ्च इ कथयति तिरसस्तिरिः। अत्र तिरसस्तिर्यलोपे इत्यस्य तिरसः तिरि अलोपे इति यत् सूत्रं पठितं तेन तिरस् इत्यस्य तिरि आदेशः भवति। का स्थितिः जाता तिरि अञ्च इ यण तिर्यञ्च इ तिर्यञ्चि। अग्रे कथयति अभत्वात् अचः इत्यल्लोपो नेति भावः नाम प्रकृते भत्वं न भवति यतोहि सर्वनामस्थानसंज्ञकः प्रत्ययः परतः वर्तते। अतः अल्लोपः अपि न भवति इति भावः। सम्यक्। तर्हि प्रथमा कथं तिर्यक् तिर्यग् तिरश्ची तिर्यञ्चि इति गत्यर्थकपक्षे इमानि रूपाणि साधितानि। अत्र सम्बोधनं च कथं हे तिर्यक् हे तिर्यग् हे तिरश्ची हे तिर्यञ्चि इत्येवमेव। पूजायां तु पूजायां विशेषं कथयति। कथयति स्वमोर्लुकि अभत्वात् लुप्तनकारत्वात् अचः इति अल्लोपाभावात् तिर्यादेशः चकारस्य संयोगान्तलोपः नकारस्य कुत्वेन ङकारः इति भावः। किं रूपं तिर्यङ् इति लभ्यते। कथं तर्हि मूलतः स्थितिः तिरस् अञ्च् सु एवं खलु सोर्लोपः। कथयति अभत्वात् अलुप्तनकारत्वात् नाम अचः इत्यस्य प्रवृत्तिः अत्र न भवति भत्वं नास्ति। अभत्वात् अलुप्तनकारत्वात् इत्युच्यते। आम् नकारस्यापि लोपः न जातः भवति नाञ्चेः पूजायाम् इति कृत्वा अभत्वमपि वर्तते। कथयति अचः इति अल्लोपाभावात् नाम अतः एव अचः इत्यस्य प्रवृत्तिः अत्र न भवति। तिर्यादेशः एवं खलु। तत्र लोपः परतः न जातः अस्ति इति कृत्वा तिर्यादेशः भवति। का स्थितिः जाता तिरि अञ्च् इति चकारस्य अधुना संयोगान्तस्य लोपः इत्यनेन लोपः किमवशिष्टं तिर्यन् इति। कुतः यतोहि चकारः एव न स्थितः तर्हि परसवर्णम् अपि न स्थितं। परसवर्णः नास्ति यदि तर्हि अनुस्वारोऽपि न स्थितः। अनुस्वारः यदि नास्ति तर्हि नकारः एव तत्र अवशिष्यते एवं खलु। अतः तिर्यन् इति लब्धम् एतावता। नस्य कुत्वेन ङकारः कुञ् प्रत्ययस्य कुः इत्यनेन ङकारः लभ्यते। तिर्यङ् इति रूपं लभ्यते। पूर्वं किमासीत् तिर्यक् इति आसीत्। तर्हि नपुंसकलिङ्गे तिर्यङ् इति पुंलिङ्गवदरूपम् अपि भवति परन्तु पूजार्थे इति स्मर्तव्यम्। द्विवचने तिर्यञ्ची इति कथयति औङः श्यां रूपं नाम तिर्यञ्च एतावत्तु पूर्वदेव भवति। तत्र श्यां रूपं नाम शी प्रत्ययः नाम शी औ स्थाने शी भवति नपुंसकाच्च इत्यनेन तिर्यञ्ची इति कथयति अलुप्तनकारत्वात् अचः इत्यल्लोपाभावात् तिरिः नाम प्रकृते तिरि आदेशः भवति। तिरि अञ्च यण भवति तिर्यञ्च। पूर्वदेव सः शब्दः औ इत्यस्य स्थाने शी तस्य इ इति अवशिष्यते तिर्यञ्ची इति रूपं तत्र सिद्धं भवति। तिर्यञ्चि इति बहुवचने पश्यन्तु जश्शसोः शेषं पुंवत् जश्शसोः शी इत्यनेन शी इति आदेशः क्रियते। अतः तत्र
तिर्यञ्चि नाम शि इत्यस्य ह्रस्वत्वेन श्रवणं भवति, तिर्यञ्चि इति रूपं सिद्धं भवति। सम्यक्। तर्हि प्रथमा विभक्तिः अत्र केवला प्रदत्ता वर्तते उभयपक्षे अपि। सम्यक्। तर्हि तत्र अन्यानि अपि रूपाणि साधयामः। सम्बोधने इमानि एव, द्वितीयायामपि इमानि एव। आदौ गत्यर्थकपक्षे सर्वाणि रूपाणि वदामः। सम्यक्। तर्हि तिर्यक् तिरश्चि तिर्यञ्चि, हे तिर्यक् हे तिर्यक् हे तिरश्चि हे तिर्यञ्चि। द्वितीया तिर्यक् तिर्यक् तिरश्चि तिर्यञ्चि, एवं खलु। तृतीयायां तत्र तिरश्चा द्विवचने तिर्यग्भ्यां, बहुवचने तिर्यग्भिः। चतुर्थी तिरश्चे तिर्यग्भ्यां तिर्यग्भ्यः। पंचमी तिरश्चः तिर्यग्भ्यां तिर्यग्भ्यः। षष्ठी तिरश्चोः तिरश्चां तिरश्चः तिरश्चोः तिरश्चां। सप्तमी तिरश्चि तिरश्चोः तिर्यक्षु इति सप्तमी बहुवचने रूपाणि। तृतीयातः आरभ्य पुंवदेवरूपाणि इति कथयन् इति उक्तवान् खलु ग्रन्थकारः। इति नलोपपक्षे, नलोपाभावपक्षे प्रथमा तत्र मूले दत्ता एव तिर्यं तिर्यञ्चि तिर्यञ्चि। संबोधनं हे तिर्यं हे तिर्यञ्चि हे तिर्यञ्चि। द्वितीया तिर्यं तिर्यञ्चि तिर्यञ्चि। तृतीयायां तत्र तिर्यञ्चा इति रूपम्, एवं खलु। सम्बोधने नाम तृतीयातः आरभ्य अन्यत् पुंवत् भवति इति यद् व्याख्यात्रा उक्तं शेषं पुंवत्, तद् नाञ्चेः पूजायाम् इति पक्षे। तर्हि तिर्यञ्चा तदभावे तिर्यङ्भ्याम्। आम्, नाम पुंवदेव, यतोहि एतत् पक्षद्वयं तु पुल्लिङ्गे अपि स्थितमेव खलु। नकारलोपः नकारलोपाभावः, एतत् पक्षद्वयं तु पुल्लिङ्गे अपि स्थितम्। अतः प्रकृते अपि नलोपाभावपक्षे अपि पुल्लिङ्गे, नलोपपक्षे अपि पुल्लिङ्गवद् एव रूपाणि, नाम पुल्लिङ्गे यथा साधितानि तद्वदेव रूपाणि। भेदः तु उभयत्र वर्तते, नाम नलोपपक्षे भेदः, नलोपाभावपक्षे च भेदः वर्तते। तत्र तिर्यग्भ्याम् इति साधितं द्विवचने, अत्र तिर्यङ्भ्याम् इति साध्यते। सम्यक्। बहुवचने तिर्यङ्भिः। चतुर्थ्यां तिर्यञ्चे तिर्यङ्भ्यां तिर्यङ्भ्यः। पंचमी तिर्यञ्चः तिर्यङ्भ्यां तिर्यङ्भ्यः। षष्ठी तिर्यञ्चोः तिर्यञ्चां एवं तिर्यञ्चः तिर्यञ्चोः तिर्यञ्चाम्, एवं रूपाणि। सप्तमी तिर्यञ्चि तिर्यञ्चोः, ततश्च तिर्यङ्क्षु। बहुवचने अत्र रूपत्रयं, पुल्लिङ्गे पठितमासीत् खलु। नाम कुगागमः अपि विशेषः वर्तते, ङ्णोः कुक्टुकुशरी इति। तस्य च चयोः द्वितीया शरीपौष्करसादरितवाच्यमित्यनेन कृत्वा तत्र क्रमशः तिर्यङ्क्षु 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 इति त्रीणि रूपाणि च भवन्ति इति बोध्यम्। तदेव अत्र विस्तरेण प्रक्रिया मया अतः नोक्ता, यतोहि तृतीयातः आरभ्य सर्वापि प्रक्रिया तत्र हलन्तपुल्लिङ्गप्रकरणे अस्माभिः पठिता वर्तते इत्यतः। सम्यक्। इति चकारान्तेषु द्वितीयः शब्दः अत्र पठितः, द्वितीयः अन्तिमश्च नपुंसकलिङ्गे। सम्यक्। व्याख्याता कथयति इति चान्ताः, नाम एवं रीत्या अत्र चकारान्ताः अपि सम्पन्नाः। अग्रे इदानीं व्याख्याता कथयति अथ तकारान्ताः निरूप्यन्ते। तकारान्तानां निरूपणम् अधुना तत्र आरभ्यते। सम्यक् कथयति यकृदिति। तत्र प्रथमः शब्दः यकृत् इति तकारान्तः स्वीकृतः वर्तते। कथयति मांसपिण्डविशेषो यकृन्नाम याज्ञिकप्रसिद्धः। इदं तु कियत् सत्यं कियदसत्यम् अथवा कियद्युक्तं कियदयुक्तम् इति विषयान्तरम्।
परन्तु अभिनवानां मीमांसकानां वेदान्तिनाम् अथवा अन्येषां च मते, वेदान्तिनां मते तु इति न कथयामि, परन्तु मीमांसकानां मते पशोः कर्तनं कृत्वा तस्य अङ्गविशेषः, यतो यकृत् अस्मत्सु अपि भवति खलु, किड्नी इति कथयामः खलु, तद्वत् कथयति पश्य याज्ञिकप्रसिद्धः इति। नाम तत्र छागस्य कर्तनं कृत्वा तस्य विविधैः अङ्गैः आहुतिदानं क्रियते। तत्र इदमपि एकम् अङ्गं भवति, यकृत् इति, नपुंसकलिङ्गे अयं शब्दः। परन्तु तद् अस्मत्सु अपि भवति, आधुनिक आङ्ग्लभाषया किड्नी इत्युच्यते खलु तद्। तर्हि पश्यन्तु, केचन वेदनाम्ना यागे, पशुयागसमये एवं रीत्या छागान् कर्तयित्वा एतादृशम् अनाचारम् अपि कुर्वन्ति। परन्तु नेदं वैदिकं कर्म इति पक्षान्तरम् अपि वर्तते सम्यक्। यतोहि अहिंसा एव अस्माकं परमः धर्मः भवति। ये तु तत्र वैदिकी हिंसा न भवति इति प्रतिपादयन्ति, सः तेषां पूर्वाग्रहविषयः जिह्वालौल्लुप्यविशेषश्च एव। सः न धर्मः, सः अधर्मः, न च वेदभगवान् तथा निर्दिशति। यत्र तादृशानि वाक्यानि वर्तन्ते तत्र समन्वयनस्य अपेक्षा वर्तते। तादृशञ्च समन्वयनं वयं कारकप्रकरणे प्रेष्य भ्रुवोर्हविषो देवता सम्प्रदाने इत्यत्र करिष्यामः। अतः सद्यः अत्र विस्तरेण न कथयन्नस्मि, विस्तरेण तत्रैव कथयिष्यामः। भवतु नाम अत्रापि मूले नास्ति, व्याख्यात्रा तथा उक्तम्, अतः ईषदुक्तम्। अस्तु, व्याख्यातुः मते व्याख्यामि। मांसपिण्डविशेषः यकृन्नाम याज्ञिकविशेषः, याज्ञिकप्रसिद्धः। नाम याज्ञिकेषु केषुचित् तथा कथितयाज्ञिकेषु एवं यकृतनाम्ना सः मांसपिण्डविशेषः व्यवह्रियते। परन्तु कोशेषु अस्माकं नाम मानवादीनामपि किड्नी यद् वर्तते तस्यापि यकृदिति नाम दृश्यते अथवा व्यवह्रियते चापि। अस्तु, यकृत् इति तकारान्तः शब्दः। सद्यः तु अस्य व्युत्पत्तिः न दर्शिता, अग्रे दर्श्येत यदि तर्हि पश्यामः। सद्यः अव्युत्पन्नं प्रातिपदिकमित्येव चिन्तयामः। कथयति स्वमोर्लुक् नाम सुप्रत्ययः अं वा प्रत्ययः भवति, प्रथमा द्विवचने द्वितीया द्विवचने वा, तयोः लुक् भवति। कथयति जष्ट्वचर्त्वे इति भावः। तकारस्य स्थाने तकारः, तस्य वावसाने इत्यनेन विकल्पेन चर्त्वे सति रूपद्वयं लभ्यते। यद्यपि मूले एकमेव प्रदत्तं वर्तते, परन्तु अध्येतारः स्वयमेव अवगमिष्यन्ति इति कृत्वा तत्र यकृद् इति रूपद्वयम् अत्र ज्ञेयं सम्यक्। अग्रे कथयति, तर्हि एकवचने रूपं द्विवचने रूपं साधयति। यकृती, जगतशब्दस्यापि एवमेव रूपं भवन्तः अवगच्छन्तु। जगद् एवमेव यकृती इति कथयति। औ प्रत्ययः आगच्छति, तस्य नपुंसकाच्च इत्यनेन शी भवति, इ इति अवशिष्यते। यकृती इति द्विवचने रूपं, जगति एवं खलु। बहुवचने यकृन्ति, जगत् इति शब्दस्यापि जगन्ति इति खलु वदामः, तद्वत् यकृन्ति कथयति। यकृत् व्याख्याता कथयति जश्शसोः शी, नाम जस् अथवा शस् अनयोः स्थाने शी इति भवति, तस्य इ इति अवशिष्यते। यकृत् इ एवं खलु। झलन्तत्वान् नपुंसकस्य झलजः, स च ऋवर्णात् परतः आगत्य तिष्ठति, मिदचोन्त्यात् परः इति परिभाषाबलात्। अतः यकृन्ति इति लभ्यते। अग्रे कथयति अनुस्वारपरसवर्णो इति भावः। नाम नकारस्य नश्चापदान्तस्य झलित्यनेन अनुस्वारः भवति, परन्तु पुनः परसवर्णत्वेन नकारः एव लभ्यते। अतः तत्र यकृन्ति इति एव रूपं लब्धं भवति। अत्र प्रथमा साधिता, अग्रे च यानि रूपाणि भवन्ति। अत्र सम्बोधने अपि एवमेव, हे यकृत्, हे यकृद्, हे यकृति, हे यकृन्ति।
व्यवहारे सम्बोधनमस्ति वा न वा इति तु द्रष्टव्यम्। अस्तु, इतः अग्रे अन्यानि रूपाणि यानि सन्ति तानि वयम् अग्रिमे पाठे साधयिष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मुनित्रयं नमस्कृत्य उक्तीः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च हलन्तनपुंसकलिङ्गप्रकरणस्यास्य अयम् 11 पाठः अस्माकं क्रमे सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।